नमः। ओम श्री श्री कृष्ण परम ब्रह्मणे नमः। श्रीमद्भगवद्गीता भगवानुवाच ऊर्ध्वमूलमदस्याकम् अस्वस्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविदु अधस्वार्धं प्रस्तुतः सस्य शेखः गुणप्रवृद्धा विषयप्रबालाः अधस्य मूलानुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न स सम्प्रदिष्टा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गतव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रस्तुता पुराणे निर्माण मोहाजित संगदोष आध्यात्मनिच्चा विनिवृत्त कामाः द्वन्द्वैर्मुक्ता सुख दुःख